ओं मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 28तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 28तमे पाठे तत्र सर्वादौ तावत् वोतो गुणवचनात् इति सूत्रव्याख्यायां कः नाम गुणः इत्येतस्मिन् विषये अस्माभिः श्रवणं कृतं, पठनं कृतं। तत्र सरलः कश्चन पन्थः आकडारादेकासंज्ञा इति सूत्रभाष्ये यः उक्तः कः नाम समासकृदन्ततद्धितान्ताव्ययसर्वनामजातिसंख्या शब्दव्यतिरिक्तम् अर्थवच्छब्दस्वरूपं गुणवचनसंज्ञं भवति इति गुणवचनस्य अयमपि कश्चन प्रकारः सरलतया अवगन्तुं शक्यः। ततः तत्रैव अस्माभिः खरुसंयोगोपधान्न इति वार्तिकं पठितं। खरुशब्दात् उकारान्तात् संयोगोपधः च यः वर्तते उकारान्तः तस्माच्च तत्र स्त्रीप्रत्ययः ङीष् इति न भवति। ङीप् इति बालमनोरमाकारस्य मते। अतः खरुः इत्येव रूपं, पाण्डुः इत्येव रूपम्। अन्यथा यदि इदं वार्तिकं नोच्येत तर्हि खर्वि पाण्ड्वि इत्यपि पक्षे अनिष्टं रूपं स्यात्। ततः बफादिभ्यश्च इति सूत्रं पठितं। बफादिगणे ये शब्दाः अन्तर्भवन्ति ते शब्दाः पठिताः। येभ्यः वा ङीप् स्यात् इति अस्य अर्थः च दृष्टः। बफी बहुः इति रूपद्वयं साधितं। तदनन्तरं कृदिकारादत्तिनः इति गणसूत्रं पठितं। नाम कृदन्तः यः वर्तते इकारान्तः शब्दः अथवा कृतप्रत्ययः यः इकारान्तः तदन्तात् तिन्नभिन्नात् शब्दात् तत्र विकल्पेन ङीष् भवति इति पठितं। तदनन्तरं तत्र रात्रिः रात्रि इति रूपद्वयं साधितं। ततः सर्वतोक्तिन्नर्थादित्येके इति अग्रिमं वार्तिकं पठितं। शकटिः शकटी इति रूपद्वयं तत्र अपि अस्माभिः साधितं। तत्र अक्तिन्नर्थात् इति उक्ते सति अजननिः इत्यादिषु तु तत्र ङीष् न भवति इति ज्ञातं। ततः परं पद्धतिशब्दः यः वर्तते तस्मात् तु ङीष् विकल्प्यते गणे पाठसामर्थ्यवशात्। तत्र हिमकाशिहतिषु च इत्यनेन पदभावः भवति इत्यपि मूले उक्तं। तच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। ततः तत्र सूत्रम् आरब्धम् अस्माभिः पुंयोगादाख्यायाम् इति। तस्य अर्थः दृष्टः। या पुमाख्या पुंयोगात् स्त्रियां वर्तते ततो ङीष् स्यात्। तद्वाचकात् शब्दात् ङीष् इति प्रत्ययः भवति। गोपस्य स्त्री गोपी इति तत्र उदाहरणम् अस्माभिः साधितं। ततः तत्र यद्यपि व्याख्यायां सूत्रार्थः अयं कथं लब्धो भवति इत्येतं विषयमादाय विस्तरेण चर्चा कृता। विशेषेण तत्र नाम गोपस्य या पत्नी भवति सा यद्यपि गवां रक्षणं न करोति सा तु गृहकार्याणि पश्यति, तथापि तद्भार्यात्वात् तद्व्यपदेशः
नाम गोपत्वव्यपदेशः तस्यां क्रियते। ततः प्रकृते नाम गोपस्य स्त्री इत्येतस्मिन् विषये पुंयोगादाख्यायाम् इत्यनेन ङीष् प्रवर्तते इति काचित् युक्तिः तत्र पठिता। किञ्च अजाद्यदष्टापि इत्यस्मात् सूत्रात् अतः इत्यस्य अनुवर्तनमत्र भवत्येव। अन्यथा तत्र इष्टस्य सिद्धिस्तु भवेत्, परन्तु अनिष्टानि अपि जायेरन् अतिव्याप्तिः अपि स्यात्। तस्मात् हरेः स्त्री शम्भोः स्त्री इति हरिशम्भुः इत्यादिभ्यः अनदन्तेभ्यः ङीष् न भवति। अतः तत्र तथैव वाक्यं तिष्ठति। नाम तत्र तादृशविवक्षायां नाम अदन्तत्वं नास्ति, अतः तादृशः प्रत्ययः तत्र न भवति इति। परन्तु या तु स्वयमेव गाः पाति तत्र तु टावेव भवति, सा तु गोपा भवति इति गतपाठस्य अन्ते व्याख्यायाम् अस्माभिः श्रुतं। गतपाठस्य अन्ते व्याख्यायाः काः पङ्क्तयः अस्माभिः पठिताः ताः सकृत् इतोपि पठामः, अग्रे च गच्छामः। गोपस्य स्त्री इति ततः उक्तं व्याख्यायां गाः पाति इति गोपः आतोनुपसर्गे कः तज्जायां तु गोरक्षणाभावे तद्भार्यात्वात् तद्व्यपदेशः ततश्च पुंयोगमाश्रित्य लक्षणया स्त्रियां वर्तमानत्वात् ङीषि यस्येति च इत्यकारलोप इति भावः। हरेः स्त्री शम्भोः स्त्री इत्यादौ न ङीष् स्त्रीप्रत्ययविधिप्रकरणे अत इत्यनुवृत्तेः या तु स्वयमेव गाः पाति न तु गोपस्य स्त्री सा तु गोपा तत्र डावेव भवति। एवं खलु अग्रे उक्तं तत्र गोपशब्दस्य स्वत एव स्त्रियां वृत्त्या पुंयोगादवृत्तेः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। सूत्रम् एतत् पुंयोगादाख्यायाम् इति आदाय इतोपि विमर्शः अग्रे व्याख्यायां कश्चन कर्तव्यः वर्तते, यः च उद्ग्रन्थे विहितः वर्तते। परन्तु सूत्रं सूत्रार्थः उदाहरणे च सूत्रार्थस्य सङ्गतिः अस्माभिः अवगता वर्तते। अतः एतत् सम्बद्धान् अन्यानपि विचारान् वयं नूनमेव शक्नुमः श्रोतुम्। तत्र एतावता 28तमः पाठः स्त्रीप्रत्यये प्रकरणस्य सम्पन्नः। अधुना तावत् 29तमः पाठः स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे आरब्धो भवति। समीचीनं। तत्र कथयति अग्रे व्याख्याता न च गोपस्य माता श्वश्रूः मातुलानि वा गोपी इति स्यादिति वाच्यम्। एवं खलु एतावता गोपस्य पत्नी गोपी भवति इति किल पठितं। परन्तु अधुना किम् उच्यते, गोपस्य माता अथवा तस्य श्वश्रूः अथवा तस्य मातुलानि अपि गोपी भवति इति न वक्तव्यम्। यतोहि पुंयोगः नाम कः तद् अत्र सम्यक्तया अवगन्तव्यम्। कथयति अकुर्वती पापं भर्तृकृतान् वधबन्धादीन् यथा लभते एवं तच्छब्दमपि इति भाष्यस्वारस्येन जायापत्यात्मकस्य एव पुंयोगस्य विवक्षितत्वात्। नाम जायायाः पतिः तदात्मकस्य नाम जायापत्यात्मकस्य नाम पत्न्याः पतेः च पत्न्याः पत्युः च परस्परं नाम तादृशसन्दर्भे यत्र पुंयोगः भवति तादृशपुंयोगः एव अत्र विवक्षितः वर्तते।
तद् भाष्यस्य एतत् स्थलं दृष्ट्वा ज्ञायते। नाम तत्र उक्तम् अकुर्वती पापं, नाम पापं न कृतवती चेदपि भर्तृकृतान् वधबन्धादीन्, नाम तत्र भर्त्रा क्रियन्ते बन्धादयः, तान् यथा लभते, नाम पत्युः पत्या कृतं पापं तस्य अपि फलं यथा लभते, एवं तच्छब्दमपि एवं सः शब्दः अपि तादृशं तत्र पत्युः योगं लभते, पुंयोगं लभते इति तत्र निदर्शनदानपूर्वकं महाभाष्ये उक्तं वर्तते इति भावः। ततः इति भाष्यस्वारस्येन एवं तदेव तद्व्याख्यातमेव अग्रे गच्छामः। कथयति दुहितरी केकयी देवकी, खलु दुहितरी केकयी देवकी इत्यादयस्तु गौरादौ पाठ्याः इति शब्देन्द्रशेखरे स्थितं। नाम केकयस्य पुत्री केकयी, देवकस्य पुत्री देवकी इत्यादयः पाठः दुहितुः अर्थे, नाम दुहिता अर्थात् पुत्री, पुत्र्यः अर्थे तत्र ङीष् वक्तव्यश्चेत् तर्हि गौरादिपाठे अन्तर्भावं कृत्वा तत्र ङीष् वक्तव्यः, न तु पुंयोगादाख्यायाम् इत्यनेन तत्र ङीष् वक्तव्यः इति भावः। अग्रे कथयति आख्याग्रहणं किम्। अयं मूले नास्ति विचारः यद्यपि, तथापि व्याख्याता सूत्रस्य स्पष्टतया बोधनाय इदम् अग्रे कथयन् अस्ति। आख्याग्रहणं किम्। कथयति प्रसूता, कथयति अयं हि शब्दः जातप्रसवाम् आह, नाम यस्याः प्रसवः जातः भवति अथवा जातः भवति प्रसवः यस्याः, तादृशीम् आह प्रसूता इति शब्दः। कथयति सः च प्रसवः पुंयोगनिमित्तकः, एवं खलु। प्रसवः यदि पुंसा योगः न स्यात् तर्हि प्रसवः कथं सम्भवेत्। पुमानादौ योगं करिष्यति, गर्भाधानं करिष्यति, ततः प्रसवः खलु भविष्यति। कथयति तन्निमित्ता चास्य स्त्रियां वृत्तिः, नाम प्रसवनिमित्ता स्त्रियां वृत्तिः वर्तते। कथयति न त्वयं पुंसि प्रसिद्धः, प्रसूतशब्दः पुंसि न प्रसिद्धः, स्त्रियामेव विधीयते, स्त्रियामेव अयं शब्दः प्रयुज्यते। पुंयोगः अस्ति अङ्गीकुर्मः, तथापि कश्चन पुरुषः प्रसूतः न भवति, प्रसूता स्त्री एव भवति। अतः न ङीष्, अतः एव ङीष् न भवति, अतः तृटावेव भवति, प्रसूता इत्युच्यते, एवं खलु। अतः या पुमाख्या पुंयोगात् स्त्रियां वर्तते इत्यस्ति। नाम तत्र पुंयोगः अपि अपेक्षितः, परन्तु पुंयोगः कीदृशः अपेक्षितः नाम सः शब्दः यः वर्तते सः पुल्लिङ्गे अपि व्यवह्रियमाणः स्यात्, तादृशः एव पुंयोगः अपेक्षितः इति भावः। सम्यक् अग्रे कथयति अत्र गोपालकादीनां प्रतिषेधः इति वार्तिकम्। अत्र आदिपदेन अश्वपालका इत्यादयः पालकान्ताः एव गृह्यन्ते, भाष्ये तेषामेव उदाहरणात्। तदाह पालकान्तान् इति मूले वार्तिकं पठितं खलु, पालकान्तान् इत्यस्ति। पालक अन्ते येषान्ते पालकान्ताः तेभ्यः पालकान्तेभ्यः न इत्युच्यते। तर्हि पालकान्तात् किन्न व्याख्याता कथयति पुंयोगलक्षणं ङीष् इति शेषः, नाम पुंयोगादाख्यायाम् इत्यनेन यः ङीष् उच्यते सः पालकान्तशब्दस्य
शब्दात् न भवति इति कथयति। गोपालिका इति एवं खलु। तत्र गोपालिका अश्वपालिका इति खलु उच्यते। व्याख्याता कथयति गोपालकस्य स्त्री इत्यर्थः। तर्हि गोपालक पालकान्तत्वं वर्तते, अतः ङीष् न भवति, टावेव भवति। ततः प्रत्ययस्थात्कादपूर्वस्यादिदाप्यसुपः इत्यनेन इत्वे सति गोपालिका इति रूपं तत्र लब्धं भवति। एवं खलु। ततः अग्रे कथयति व्याख्याता। तत्र उदाहरणान्तरमपि अस्ति खलु। अश्वपालिका, अश्वपालकस्य स्त्री अश्वपालिका, तदपि एवमेव अवगन्तव्यम्। एवं किल। ततः व्याख्याता कञ्चन विचारमत्र उपस्थापयन्नस्ति। यद्यपि मूले सः विचारः नास्ति, तथापि वयं मूले प्रदत्तम् उदाहरणद्वयम् अवगत्य अग्रिमं विचारं शृणुमः, यथामति अवगन्तुं यत्नं कुर्मः। कथयति गवां पालकः इति विग्रहे षष्ठीसमासे सुपो लुकि गोपालक शब्दः। एवं खलु। गो आं पालकसु इति भवति खलु। षष्ठी इत्यनेन समासः भवति, प्रातिपदिकसंज्ञा सुलुक् गोपालक इति भवति। कथयति तत्र किं शेषे षष्ठी उत कर्तृकर्मणोः कृति इति कर्मणि षष्ठी, कृद्योगषष्ठी उच्यते। कृति कृद्योगे सति कृदन्तं पदं यदि भवति तर्हि कर्तरी षष्ठी भवति, अपि च कर्मणि अपि षष्ठी भवति। प्रकृते उच्यते गवां पालकः, अत्र कर्तरि षष्ठी वर्तते वा कर्मणि षष्ठी वर्तते वा इति। यतोहि पालक इति कृदन्तत्वं वर्तते, अतः कृद्योगे सति गावः अत्र कर्मरूपाः दृश्यन्ते, अतः कर्मणि षष्ठी वक्तव्यं खलु इति शङ्क्यते। तत्र कथ्यते न तावदाद्यः, नाम सम्बन्धषष्ठी नास्ति। सम्बन्धषष्ठी नाम शेषे षष्ठी इत्यनेन विहिता षष्ठी नास्ति। कुतः कथयति प्रत्ययलक्षणमाश्रित्य टापः समासावयवात्, नाम प्रत्ययलक्षणत्वमाश्रित्य स्टाप् यः वर्तते सः समासावयवभूतः भवति। कथयति पालकशब्दात् उत्पन्नसुपः परत्वेन असुप इति निषेधात् प्रत्ययस्थात्कादे इति इत्वानुपपत्तेः। नाम तथा यदि अङ्गीकुर्मः, आद्यं पक्षं यदि अङ्गीकुर्मः, शेषे षष्ठी इति अङ्गीकुर्मः यदि, तर्हि तत्र प्रत्ययलक्षणत्वं समाश्रित्य, नाम लुप्तः यः प्रत्ययः तमाश्रित्य टापः समासावयवात्, टाप् समासावयवभूतः भवति खलु। यः उत्पन्नः सुपः, यः उत्पन्नः भवति सुप्, टाप् तस्मात् परतः भवति, अतः असुपः इति निषेधः उपतिष्ठते। प्रत्ययस्थात्कात् पूर्वस्यादिदाप्यसुपः इत्यत्र उच्यते खलु। अतः इत्वस्य उपपत्तिर्न जायते, इत्वम् अत्र नोपपद्यते, अपेक्षितं तु तत्। एवं खलु। अग्रे कथयति न च अस्तु कर्मणि षष्ठी इति पक्षः, न कर्मणि षष्ठी इत्यपि पक्षः मास्तु। एवं खलु। यतोहि अयं षष्ठीविचारः क्व प्रचलति, गवां पालकः इति विग्रहे तत्र कीदृशी षष्ठी अस्ति इति बहवः। शेषषष्ठी यदि उच्यते तर्हि समस्या भवति इति उक्तमेव। कर्मषष्ठी यदि उच्यते तर्हि किं स्यात्, कथयति गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति वचनेन, सुबुत्पत्तेः प्रागेव
पालकशब्देन एषा परिभाषा गतिकारकोपदानां कृद्भिः सह समासवचनम् इति अग्रे पठिष्यते समासेषु कर्तृकरणकृताबाहुल्यम् इत्यत्र। किञ्च कर्तृकर्मणोः कृति इति सूत्रमपि अस्माभिः अग्रे पठिष्यते कारकप्रकरणे। एवं खलु? कथयति इति वचनेन सुबुत्पत्तेः प्रागेव पालकशब्देन प्रातिपदिकेन गवाम् इति षष्ठ्याः समासे सति। एवं खलु? समासात् उत्पन्नस्य टापः सुपः परत्वाभावेन इत्वस्य निर्बाधत्वम् इति वाच्यम्। एवं खलु? न च अस्तु इति उक्तं, न च एवं वाच्यम् इत्यत्र अन्वयः वर्तते। न च अस्तु इति उक्तं खलु उपरि। कुतः कथयति त्रिजगाभ्यां कर्तृकारकषष्ठ्याः समासनिषेधात् अग्रे पठिष्यते। त्रिजगाभ्यां कर्तरी इति षष्ठी समासनिषेधप्रपञ्चने उच्यते। एवं खलु? कथयति इति चेत् मैवं नाम तथा न। एवं खलु? परन्तु त्रिजगाभ्यां कर्तरी इत्युच्यते खलु, कर्मणि इति न उच्यते खलु। तत्र ननु च अस्तु कर्मणि षष्ठी इति खलु उच्यते। तर्हि तस्य अर्थः भवति कर्तृर्थत्रिजगाभ्यां षष्ठी न समस्यते इति। कर्तृर्थे विहितः यः त्रिज् अथवा अक तदन्ताभ्यां षष्ठी न समस्यते इत्युच्यते। प्रकृते पालकः इत्यत्र कर्तृर्थे एव वर्तते खलु। एवं तर्हि युज्यते, नाम षष्ठीसमासस्य निषेधः युज्यते। मैवं नाम इति चेत् इति यदि कथयति तर्हि एवं न वक्तव्यं। कुतः कथयति गाः पालयति गोपालः, नाम प्रकारान्तरेण अत्र समासान्तरमेव अत्र उच्यमानं वर्तते। किं गाः पालयति इति गोपालः, कर्मणि अण्, उपपदसमासः, नाम गोशस् पाल अण्, गोपाल एव गोपालकः, स्वार्थिकः कप्रत्ययः वर्तते। नाम गाः पालयति इत्येतस्मिन् अर्थे गोपालशब्दः साधितः सम्यक्। कर्मणि अणि यतः कुम्भं करोति इति कुम्भकारः खलु, तद्वत् गाः पालयति इति गोपालः उपपदसमासः भवति। अयञ्च समासः अग्रे अस्माभिः उपपदमतिङ् इति समासपठनवेलायां विस्तरेण पठिष्यते। ततः उक्तं गोपाल एव गोपालकः, स्वार्थिकः कप्रत्ययः, स्वार्थिकः कः, अयं कप्रत्ययः तद्धितेषु पठिष्यते। अग्रे कथयति तद्धितावयवत्वात् सुबुलुकु इति। एवं खलु? सुब्लुकि सति गोपालक इति भवति, तदेव कथयति गोपालकस्य स्त्री गोपालिका इति व्युत्पत्त्याश्रयणात्। नाम एवं रीत्या अत्र एतादृशीं व्युत्पत्तिम् आश्रित्य गोपालिका इति रूपं साधयितुं शक्यते। षष्ठीसमासः एव स्वीकर्तव्यः इति नास्ति। अग्रे कथयति न ह्यत्र टापः सुपः परः केन व्यवधानात्। न हि अत्र टाप् सुपः परः, नाम टाप् अत्र सुपः परतः न भवति, केन नाम क इति प्रत्ययेन मध्ये व्यवधानं वर्तते। अतः अग्रे कथयति अस्तु वा शेषषष्ठ्या समासः, नाम षष्ठीशेषे इत्यनेन समासः वा भवतु, तत्रापि कञ्चन प्रकारं बोधयति सिद्धेः। एवमपि न टाप् सुपः परः, कुतः शेषत्वविवक्षायामपि वस्तुतः कारकतया सुबुत्पत्तेः प्रागेव शेषषष्ठ्या समासप्रवृत्तेः। अतः एव प्रकृतसूत्रे उपपदमतिङ् इति सूत्रे च भाष्ये कुम्भकारपदे सुबुत्पत्तेः प्रागेव कुम्भस्य इति शेषषष्ठ्या समासः उपन्यस्तः सङ्गच्छते इति शब्देन्दुशेखरे प्रपञ्चितम्। सः च अयं विषयः उपपदसमासपठनवेलायाम् अस्माभिः पठिष्यते सम्यक्। अतः सर्वेपि विचाराः अग्रे आगमिष्यन्ति एते।
एवं खलु। अतः आगमिष्यमाणानां प्रकरणानाम् अत्र परिचयः ईषदपेक्षितः। तदनन्तरम् एते विचाराः पूर्णतया अवगन्तुं शक्यन्ते। अतः भवन्तः कारकप्रकरणं समासप्रकरणं च पठित्वा, कारकप्रकरणेपि विशेषेण सम्बन्धषष्ठिम् अपि च कृद्योगषष्ठिं पठित्वा ततः उपपदसमासविधानं च पठित्वा कुम्भकार इत्यादिषु सर्वम् अपि विचारं सूक्ष्मतया अवगत्य अत्र पुनः यदि भवन्तः पश्यन्ति तर्हि एषः विचारः पूर्णतया स्पष्टः भवति। अस्तु, शेखरस्थः अयम् उद्ग्रन्थस्थः विचारः अत्र उक्तः। मूलं तु अस्माकं स्पष्टमेव स्यात् अहमिति भावयामि। अधुना अत्र वार्तिकम् एकम् अग्रे वर्तते, तदस्ति अस्माभिः पठनीयम्। व्याख्याता तत्र इङ्गितं करोति। सूर्याद्देवतायाम् इति मूले उक्तं, सूर्याद्देवतायां चाब्वाच्यः इति। सूर्यात् नाम सूर्य इति शब्दात् देवतायाम् एवं खलु। नाम पुंयोगे सति देवता यदि वाच्या भवति, स्त्री काचित् नाम स्त्रियां देवता विवक्षिता भवति, तदा सूर्यशब्दात् चाप् प्रत्ययः भवति खलु। व्याख्याता कथयति, देवता भूतायां स्त्रियां पुंयोगात् वर्तमानात् सूर्यशब्दात् चाप् वक्तव्यः इत्यर्थः इति वार्तिकस्य अर्थं कथयति। ततः अग्रे पुंयोगात् इति ङीषोपवादः, नाम पुंयोगादाख्यानम् इत्यनेन यः ङीष् प्राप्तः भवति तस्य अयम् अपवादः वर्तते। चपाबितौ नाम चापि चकारस्य इतसंज्ञा भवति, पकारस्यापि इतसंज्ञा भवति, आ इति अवशिष्यते। सम्यक्। ततः तत्र कथयति, सूर्य इति मूले उक्तं खलु, सूर्यस्य स्त्री देवता सूर्या इति इत्युच्यते। चापि सवर्णदीर्घः नाम सूर्यशब्दात् चाप् भवति, तस्य आ इति अवशिष्यते, सूर्य आ सवर्णदीर्घः सति सूर्या इति सिद्ध्यति। एवं खलु। ततः देवतायां किम् इत्युच्यते। नाम देवता तत्र उक्तं खलु, सूर्यात् देवतायां चाप् वाच्यः, देवता यदि काचित् विवक्षिता वर्तते तदा एव तत्र चाप्। यदि तु देवता नास्ति, काचित् मानुषी अस्ति, नाम सामान्या वर्तते, देवता या नास्ति, सूर्यस्य स्त्री वस्तुतः सन्ध्या उच्यते, सन्धिकालः अथवा छायाविशेषः अपि उच्यते। कश्चन अन्यः नाम सूर्यः, तस्य काचित् पत्नी सञ्जाता, सा सूरी इत्युच्यते। नाम सूर्य इत्यस्यैव काचित् अन्या पत्नी, सा सूरी इत्युच्यते। तदेव कथयति देवतायां किं कथयति, सूर्यस्त्रियां देवतात्वाव्यभिचारात्, देवतात्व अव्यभिचारात् इति प्रश्नः इति उच्यते। अतः सूरी कुन्ती नाम ङीषि सूर्यतिष्या अगस्त्यमत्स्यानां य उपधायाः इत्यनेन यकारलोपः भवति, अतः सूरी इति भवति। यस्य चेति इकारलोपः इति अकारलोपः, नाम सूर्य इत्यत्र अकारः यः वर्तते तस्य लोपः भवति, यकारस्यापि लोपः भवति, सूर् इति अवशिष्यते। ततः ङि प्रत्ययः भवति, सूरी इति तत्र अवशिष्यते। एवं खलु। इति कश्चन विशेषः अत्र वर्तते। ततः तत्र उक्तं च मानुषीयं कथयति, इयं कुन्ती मानुषी न तु देवता इत्यर्थः।
मनुष्यरूपा एषा वर्तते, देवता नास्ति। एतच्च महाभारतादौ स्पष्टम् कथयति अग्रे। न च सूर्याद्देवतायान्न इत्येवोच्यताम्। एवं खलु मूले किमुक्तं? सूर्याद्देवतायाञ्चावाच्यः इति अस्ति वार्तिकं, परन्तु एषः किं कथयति? सूर्याद्देवतायान्न इत्येव उच्यताम्। कथयति ङीषि निषिद्धे टापा एव सूर्या इति सिद्धेः इति वाच्यम्। ङीषः निषेधः क्रियतां, सूर्य इति सेत्स्यति एव खलु, वा न वा? अतः टापा एव सेत्स्यति, चाप् कुतः? कथयति टापि हि सति पित्वात् अनुदात्तत्वम्, अनुदात्तौ सुप्पितौ इत्युक्तेः। एवं टापि सति अत्र पित्वं भवेत्। तर्हि पित्तु चापि अस्ति इति चेत् अग्रे उक्तं चापि तु चितः इति अन्तोदात्तत्वमिति भेदः। तथा चेत् अन्तोदात्तत्वं भविष्यति। चितः इति सूत्रमेव वर्तते, अग्रे च तत् अस्माभिः पठिष्यते। एवं खलु इति एतदर्थं चावाच्यः, चाप्रत्ययः विधेयः, स्वरभेदः अपेक्षितः इत्येतदर्थम्। आम्, सूर्यस्य पत्नी तत्र सूर्या भवति, तया किं विवक्षितं? छाया वा अथवा सन्ध्या वा? तत्र ऐतिह्यं किं? तदर्थं महाभारतं द्रष्टव्यं। कः च सः सूर्यः आसीत् यस्य पत्नी कुन्ती आसीत्, तद् महाभारतादौ द्रष्टव्यम्। समीचीनं। ततः अग्रे कथयति, अग्रे अग्रिमं सूत्रं वर्तते। अधुना व्याख्याता तत्र इङ्गितं करोति। इन्द्रवरुण आनुगागम इति सूत्रमादौ अस्माभिः पठनीयम्। इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणामानुकू इति अस्ति सूत्रम्। सूत्रे द्वे पदे स्तः। प्रथमं पदं तावत् इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणाम् इति षष्ठ्यन्तं, षष्ठीविभक्तेः बहुवचनान्तम्। आनुकु इति प्रथमान्तं, प्रथमविभक्तेः एकवचनान्तं। सम्यक्। ततः अन्यतो ङीष् नैव, आदौ अत्र अनुवृत्तिविचारः अपि करिष्यते। विग्रहं कुर्मः। व्याख्याता किं कथयन्नस्ति अग्रे? सः सूत्रार्थं प्रति गच्छन्नस्ति साक्षात्। अस्तु, अत्र तदेव इन्द्रश्च वरुणश्च भवश्च शर्वश्च रुद्रश्च मृडश्च हिमञ्च अरण्यञ्च यवश्च यवनश्च मातुलश्च आचार्यश्च। इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याः तेषाम्। इन्द्रवरुणभवशर्वरुद्रमृडहिमारण्ययवयवनमातुलाचार्याणाम्। एवम् इतरेतरयोगद्वन्द्वसमासः अत्र भवति। आनुकु इति प्रथमान्तं भवति। अन्यतो ङीष् इत्यस्मात् सूत्रात् ङीष् इत्यनुवर्तते। ततः तद्व्याख्याता अपि कथयिष्यति। प्रातिपदिकात्, ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकात्, अनुपसर्जनात् प्रत्ययः परश्च स्त्रियाम् इत्येते अन्ये अपि अधिकाराः अत्र लभ्यन्ते। अतः प्रकृते तत्र नाम सूत्रार्थः द्रष्टव्यः। व्याख्याता किं कथयति? आनुगागम इति मूले उक्तं खलु, येषाम् आनुगागमः स्यात् ङीश्च। कथयति व्याख्याता? कित्वात् आगमलिङ्गादिति भावः, नाम कित्वं तस्य विहितं। कित्वं विहितं चेत् आद्यन्तौ टकितौ इति परिभाषा उपतिष्ठते।
अतः आगमत्वम् अस्य ज्ञायते न तु अयं प्रत्ययः आगमः अयम् इति च अत्र अवगन्तव्यं। सम्यक् कथयति ङीश्चेति नान्यतो ङीष् इत्यतस्तदनुवृत्तेरिति भावः। एवं खलु। अग्रे व्याख्याता किं कथयति पुंयोग एवेष्यते मूले च किमुक्तम् इन्द्रादीनां षण्णां मातुलाचार्ययोश्च पुंयोगे एव इष्यते कः इति आनुगागमः इति वा एवं कथयति पुंयोगात् इत्यनुवृत्तेः नाम पुंयोगात् इति अनुवर्तते इति भावः। तेषां स्त्रीत्वे पुंयोगं विना अप्रवृत्तेश्च इति भावः। नाम तत्र पुंयोगः यदि न भवति स्त्रीलिङ्गत्वं नोपपद्यते एव पुंयोगः अपेक्षित एव इति भावः। कथयति ननु एवं पुंयोगात् इत्येव सिद्धे ङीष् विधिर्व्यर्थः इत्यतः आह नाम पुंयोगादाख्यायम् इत्यनेन एव ङीष् भवितुमर्हति खलु। तर्हि अत्र कुतः एते शब्दाः पठनीयाः इति चेत् अग्रे आह किमाह तत्रेति मूले पठनीयं तत्र ङीषि सिद्धे आनुगागममात्रं विधीयते इति। एवं खलु नाम ङीषि सिद्धे नाम ङीष् प्रत्ययः तु सिद्धः भवति प्राक्तनसूत्रेण अतः आनुगागमः एव अत्र विधीयते इति भावः। इन्द्रादीनां षण्णां व्याख्याता कथयति तत्र इन्द्रादिषु षट्सु मातुलाचार्ययोश्च पुंयोगादित्येव ङीषि सिद्धे तत्सन्नियोगेन आनुगागममात्रं विधीयते इत्यर्थः एतेन सूत्रेण। इतरेषां चतुर्णाम् उभयं चत्वारः के अवशिष्टाः तत्र व्याख्याता कथयति हिमारण्य यवयवनानां तु आनुक् ङीश्च इति उभयं विधीयते एतदुभयमपि तत्र विधीयते इति भावः। एवं खलु कथयति तत्र पुंयोगस्य असम्भवात् इति भावः। तत्र पुंयोगस्य सम्भवः नास्ति। कथं सम्भवः नास्ति तद् अनुपदमेव उदाहरणानि यदा पठिष्यामः तदा ज्ञास्यते। कथयति इतरेषामिति तत् पठितमेव अस्तु। इन्द्राणि इति इदानीं क्रमशः उदाहरणानि उच्यन्ते। इन्द्राणि इति कथयति आनुकिककारः इति इन्द्रस्य पत्नी इति विग्रहः तत्र कर्तव्यः सम्यक्। अतः तद् इन्द्रशब्दात् कथयति आनुकिककारः इति ङीष् अपि विधेयः खलु इन्द्र ङीष् आनुगागमः ककारः इति उकारः उच्चारणार्थः आन् इति अवशिष्यते कित्वादन्तावयवः अतः इन्द्र आन् इ अग्रे कथयति सवर्णदीर्घः इन्द्र आन् इत्यनयोः सवर्णदीर्घः भवति इन्द्रान् इ इन्द्राणि णत्वम् अट्कुवाङ्मम् इत्यनेन इन्द्राणि इति रूपं सिद्धं भवति। ततः अग्रे कथयति वरुणानि भवानि शर्वाणि रुद्राणि मृडानि इत्युदाहरणानि सुगमत्वात् उपेक्षितानि नाम सरलानि अतः वृथा उक्त्वा गौरवं न कर्तव्यं। सूत्रे शब्दाः उक्ताः वर्तन्ते अध्येतारः स्वतः एव अत्र उदाहरणानि ज्ञास्यन्ति। एवं खलु तदेव वरुणस्य पत्नी वरुणानि भवस्य पत्नी भवानि शर्वस्य पत्नी शर्वाणि रुद्रस्य पत्नी रुद्राणि मृडस्य पत्नी मृडानि डकारव्यवधानकारणात् णत्वं न भवति मृडानि इत्यत्र। अग्रे कथयति दीर्घोच्चारणं विना अनुग्विधौ तु नाम आनुकिति न क्रियेत अनुकित्येव क्रियेत तदापि सवर्णदीर्घेण सर्वत्रापि आनि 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 इति लप्स्यते एव खलु। अतः अनुग् इत्येव विधीयताम् आनुग् इति उक्त्वा कुतः
मात्रागौरवं क्रियते तर्हि कथयति अनुग्विधौ तु पररूपापत्तिः तथा चेत् पररूपं स्यात्। कथयति अकारोच्चारणस्य अल्लोपनिवृत्त्या चरितार्थत्वात् इति। नाम अकारोच्चारणसामर्थ्यात् नाम अनुक् इत्यत्र अकारोच्चारणसामर्थ्यात् अतो लोपः इत्यनेन अल्लोपस्य निवृत्तिः स्यात्, अल्लोपः अपि न स्यात्, अतः पररूपमेव स्यात्। अतः तत्र इन्द्रस्य पत्नी इन्द्राणी इति न स्यात्, इन्द्रणी इति स्यात्। वरुणनी, भवनी, शर्वणी, रुद्रणी, मृडनी इत्यादीनि अनिष्टानि रूपाणि स्युः इति भावः। कथयति नुग्विधौ तु नाम नुग्विधिः एव यदि क्रियेत तर्हि तु अल्लोपापत्तिः इति अन्यत्र विस्तरः। यदि नुगेव विधीयेत तर्हि तु अकारलोपः स्यात्, अल्लोपापत्तिः इति अन्यत्र चर्चितं वर्तते इति भावः। एवं खलु? अस्तु, अतः आनुगेव विहितः इति अर्थः। इति आद्याः 6 उक्ताः व्याख्यात्राभिः, अवशिष्टाः ये 4 तत्र कश्चन विशिष्टः अर्थः अपेक्षितः। अतः तत्र विशेष अर्थप्रतिपादकानि वार्तिकानि अग्रे पठ्यमानानि सन्ति। अतः तानि पठन् वयम् अवशिष्टस्य शब्दचतुष्टयस्यापि उदाहरणानि अत्र ज्ञास्यामः। कथयति हिमारण्ययोर्महत्त्वे, मूले अस्ति खलु वार्तिकं, हिमारण्ययोर्महत्त्वे। तत्र मृड इति शब्दानन्तरं हिमशब्दः वर्तते, पुनश्च अरण्य इति शब्दः वर्तते। कथयति इति वार्तिकं नाम वार्तिकं वर्तते। कथयति महत्त्वविशिष्टे हिमे अरण्ये च वर्तमानयोः आनुङीषौ इत्यर्थः। एवं खलु? हिमे अरण्ये नाम महत्त्वविशिष्टे हिमे अरण्ये च वर्तमाने नाम हिमशब्दः अरण्यशब्दः च। अस्मात् अस्य नाम एतत् शब्दद्वयस्य आनुगागमः ङीष् इति प्रत्ययः च कदा तदैव महत्त्वार्थः यदा विवक्षितः भवति। महत्त्वं नाम तदेव आधिक्यं यदा विवक्षितं वर्तते, विवक्षितं भवति यदा तदा महद्धिमं हिमानीति, अत्यधिकं हिमं हिमानी इत्युच्यते। तत्र आनुङीश्च कथयति महत्त्वयोगे स्त्रीत्वम् अत एव ज्ञेयं नाम विधानसामर्थ्यादेव महत्त्वार्थयोगे सति अत्र स्त्रीत्वमपि ज्ञेयम् इति भावः। अग्रे अरण्यानि इति उच्यते। तत्र महत् अरण्यम् एवं खलु, यत्र बहवः वृक्षाः भवन्ति तादृशम् अरण्यम् एवं खलु अरण्यानि इति उच्यते। अरण्य ङीष् आनुगागमः अपि अरण्यानि इत्युच्यते। सघनं जलं सघनं वनम् इति उच्यते खलु, यत्र आतपः अपि न प्रविशति तथा महदेव अरण्यम् अथवा अत्यधिकम् अरण्यम् अरण्यानि इति उच्यते। ततः अग्रे यवाद्दोषे इत्यस्ति। दोषे यवशब्दः अस्ति खलु अग्रिमः 9. तदनन्तरं यवन मातुल आचार्य आहत्य कति शब्दाः सन्ति? इन्द्रवरुण भव शर्व रुद्र मरुड हिम अरण्य यव यवन मातुल आचार्य 12 वर्तन्ते। अस्तु, कथयति इति वार्तिकं नाम एतदपि वार्तिकमस्ति। मूले महद्धिमं हिमानि महदरण्यम् अरण्यानि इत्युक्ते यवाद्दोषे इति वार्तिकमुच्यते खलु।
व्याख्याता कथयति आनुङीषौ इति शेषः, आनुगागमः ङीष् इति च दोषार्थे भवति इति भावः। यवशब्दात् कथयति दुष्टयवे वृत्तौ स्त्रीत्वम् अत एव ज्ञेयम्, एवं खलु। दुष्टयवार्थे स्त्रीत्वं विधानसामर्थ्यादेव ज्ञेयम् इति भावः। दुष्टो यवः यवानी अर्थात् नष्टः यः यवः, एवं खलु। यत्र कीटाः उत्पन्नाः अथवा दुर्गन्धः जायमानः अस्ति, सम्यक्तया संरक्षणं न कृतं, तादृशः यवः यवानी इत्युच्यते। अग्रे शब्दः वर्तते सूत्रे यवन, तत्र वार्तिकमुच्यते अर्थनिर्णायकं यवनाल्लिप्याम् इति कथयति। इत्यपि वार्तिकं, नाम इदमपि वार्तिकं वर्तते। कथयति लिपिः अक्षरविन्यासः, लिपिः अक्षरविन्यासविशेषो भवति, यथा ब्राह्मी, देवनागरी, गुरुमुखी इत्यादिकं। कथयति तत्र लक्षणया वृत्तौ आनुङीषौ इत्यर्थः, एवं खलु। आनुङपि भवति ङीषपि भवति इति अर्थः तत्र उच्यते। सम्यक्। एवं तर्हि नाम तदेव यवनानां लिपिः, मूले उक्तं खलु, यवनानां लिपिः यवनानि। लक्षणावृत्तिः कुतः चर्च्यमाना अस्ति इत्यत्र किं स्वारस्यं स्यात् इति द्रष्टव्यम्। सत्यं, यवन एवं यवनाः यद्यपि पुमांसः अपि भवन्ति खलु, अतः तेषां या लिपिः भवति सा लिपिः यवनानी इत्युच्यते। लक्षणां पुरस्कृत्य प्रयोगस्य निर्वाहः क्रियते इति भावः। तर्हि अस्माकं कात्यायनादीनां समये अपि यवनानां लिपयः उपलब्धाः आसन्। पश्यन्तु, यद्यपि कात्यायनादीनां समयः तथा महाभारतकालात् प्राक्तनकालः स्यात् इति तु न स्यात्, मतभेदाः सन्ति। अस्तु, अग्रे उच्यते महाभारतकालानन्तरं न स्यात्, यतोहि महाभारतस्य तत् सूर्यात् देवतायां चाब्वाच्यः इति उक्तं खलु, तत्र सूर्य इत्यादि प्रसङ्गः अपि आयातः, कुन्ती इत्यादिकम्। अतः ऐतिह्यमपि द्रष्टव्यं भवतु। अग्रे मातुलशब्दः वर्तते सूत्रे, आचार्यशब्दश्च वर्तते, तद्विषये अपि एकं वार्तिकं वर्तते। मातुलोपाध्याययोरानुग्वेति, मूले उक्तं खलु, मातुलोपाध्याययोरानुग्वा इति। इदमपि वार्तिकम्, अत्र पुंयोगादिति सम्बध्यते। एतत् शब्दद्वये पुंयोगादिति इत्यस्य सम्बन्धः अस्ति। अग्रे उक्तं हिमादिषु इव अत्र असम्भवाभावात्। अत्र असम्भवः नास्ति, अत्र पुंयोगः भवितुमर्हति। हिमादिषु तु पुंयोगः नासीत्, अतः तत्र विशिष्टः अर्थः उक्तः। अत्र तु पुंयोगः सम्भवति। आचार्यस्य पत्नी भवितुमर्हति, मातुलस्य पत्नी भवितुमर्हति, एवं खलु। आनुक् तु विकल्प्यते, तदेव कथयति। अत्र आनुगेव तु विकल्प्यते। कथयति आनुगभावे अपि पक्षे ङीष् भवत्येव, नाम यस्मिन् पक्षे आनुग् न भवति तस्मिन् पक्षे ङीष् तु भवत्येव। कथयति मातुलान् नित्यं प्राप्ते उपाध्यायात् अप्राप्ते विभाषा इयम्, एवं खलु। उपाध्यायशब्दोऽपि परिगणितः, उपाध्यायशब्दः च सूत्रे नास्ति, एवं खलु। अतः उभयत्र विभाषा अस्ति एषा, प्राप्तविभाषा अस्ति एषा।
इदं वार्तिकम् इत्यर्थः। इदं वार्तिकम् उभयत्र विभाषा अस्ति इति भावः। कथयति मातुलानी मातुलीति मूले उक्तं खलु। मातुलस्य स्त्री इत्यर्थः। तर्हि आनुकः ङीषश्च आनुङीषोः पक्षे मातुलानी इति तदभावे मातुली इति भवति। सम्यक्। ततः उपाध्यायानि उपाध्यायी इति उक्तम् एवं खलु। अतः उपाध्यायशब्दस्यापि अस्मिन् वार्तिके उपसङ्ख्यानं कृतम्। अतः अत्रापि आनुक् ईश् भवतः आनुक् च विकल्प्यते। अतः उपाध्यायानि इति आनुक् ङीषपक्षे, उपाध्यायी इति ङीषः पक्षे। सम्यक्। अग्रे उच्यते या तु स्वयमेव अध्यापिका तत्र वा ङीष् वाच्यः। एवं खलु। या च स्वयमेव अध्यापिका भवति तत्र तु विकल्पेन ङीष् वक्तव्यः भवति इति भावः। एवं खलु। उपाध्यायी उपाध्याया तावदेव। इदमपि वार्तिकमेव। तद् व्याख्याता कथयति इदं तु वार्तिकं तृतीये इङश्च इति सूत्रे पठितं। या स्वयमेव अध्यापयति सा तु उपाध्यायस्य स्त्री। तत्र पुंयोगाभावेऽपि केवलङीषविकल्पो वाच्यः इत्यर्थः। युगान्तरे ब्रह्मवादिन्यः स्त्रियः सन्ति तद्विषयं। पुरा युगेषु नारीणां मौञ्जीबन्धनमिष्यते अध्यापनं च वेदानां सावित्रीवचनं तथा। पश्यन्तु, पुरायुगे नाम प्राचीने काले नारीणां तत्र मौञ्जीबन्धनं नाम संस्कारविशेषः भवति स्म। अध्यापनं च वेदान् अध्यापयन्ति स्म ताः। सावित्रीवचनं तथा नाम गायत्रीपाठादिकं सर्वं कुर्वन्ति स्म। तेन कलियुगेन कर्तव्यमिति नास्ति। अस्तु। तत्र युगान्तरे ब्रह्मवादिन्यः स्त्रियः सन्ति इति कथयति खलु। नाम ब्रह्मवादिन्यः नाम ब्रह्म नाम वेदः। वेदं वदन्ति स्म। मन्त्रद्रष्टर्यः अपि आसन् तादृश्यः स्त्रियः। अतः एतादृशप्रसङ्गैः ज्ञायते यत् स्त्रीणामपि वेदाधिकारः अस्ति। परन्तु अत्र केचन कथयन्ति युगान्तरे नाम अधुना न, कलियुगे न, तदा एव इति, अधुना न इति कथयन्ति। परन्तु तथा नास्ति। तथा निषेधः कैश्चित् क्रियते, परन्तु तत्सर्वैः प्रामाण्येन नाङ्गीक्रियते इति स्मरणात् नाम स्मृत्यादिषु एवम् उक्तं वर्तते। अतः उपाध्यायी उपाध्याया इति यदा स्वयमेव अध्यापिका भवति सा तत्र तु ङीष् विकल्पेन वक्तव्यः। तत्र आनुकः प्रसङ्गः नास्ति। आम्, उपाध्यायस्य पत्नी चेत् उपाध्यायानि उपाध्यायी इति एतदुभयम् अपि भवति इति भावः। सम्यक्। इदानीम् अवशिष्टः आचार्यशब्दः सूत्रे अन्तिमः। उपाध्याय इति नासीत्, वार्तिककृता उक्तः, अतः सः निवेशितः। कथयति आचार्यानीति। तत्र मूले वार्तिकमस्ति खलु, तत्र आदौ व्याख्याता इङ्गितं करोति आचार्यादणत्वञ्च उक्तं खलु मूले। आचार्यादणत्वञ्च नाम आचार्यशब्दात् अणत्वं न भवति, अणत्वं भवति इति भावः। अतः कथयति आचार्यस्य स्त्री इत्यर्थः। एवं खलु। अतः आचार्यस्य स्त्री इत्येतस्मिन् अर्थे तदेव आनुक् भवति, ङीष् भवति, णत्वं प्राप्तं भवति, तस्य णत्वस्य निषेधः क्रियते। आचार्यस्य स्त्री आचार्याणि। एवं खलु। पुंयोगः इत्येव इत्युच्यते। पुंसायोगः पुंयोगे सत्येव इदमपि। आचार्या स्वयं व्याख्यात्री। या तु आचार्यस्य स्त्री न भवति, परन्तु स्वयं व्याख्यानं करोति, सा तु आचार्या भवति। सम्यक्। व्याख्याता कथयति
इत्यपि वार्तिकं चकारः आनुङीषो समुच्चयार्थः। वार्तिके चकारः आनुङीषोः अपि विधानाय तयोः अपि अत्र समावेशः भवतु एतदर्थं। कथ्यते आचार्यानि इति आचार्यस्य स्त्री इत्यर्थः अट्कुवाङ् इति णत्वं न भवति। एवं खलु। यथा तत्र शर्वाणि इत्यादिषु शर्वाणि एवं शर्वाणि इन्द्राणि इत्यादिषु णत्वं विहितं तादृशं णत्वं न अत्र भवति इति भावः। कथयति उपनीयतु यः शिष्यं वेदम् अध्यापयेत् द्विजः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते एकदेशम् उपाध्यायः इति स्मृतिः। शिष्यस्य उपनयनं कृत्वा वेदं तम् अध्यापयति यः द्विजः सकल्पं सरहस्यं कल्पसहितं कल्पसूत्रसहितं रहस्य ग्रन्थसहितं च अध्यापयति यः सः आचार्यः भवति। तमाचार्यं प्रचक्षते, तम् आचार्यं प्रचक्षते कथयन्ति शास्त्राणि वा अथवा विज्ञाः वा धर्मशास्त्राणि वा। एकदेशम् उपाध्यायः इति स्मृतेः। यः कस्यचित् वेदस्य एकदेशम् अध्यापयति सः उपाध्यायः इति च स्मृतौ उक्तं वर्तते। एते अर्थाः उक्ताः तावदेव इत्यस्ति। पुंयोग इत्येव मूले उक्तं खलु पुंयोगे एव ङीष आनुज्ञीषौ या स्वयमेव व्याख्यात्री वर्तते सा तु आचार्या इत्येव भवति। तदग्रे कथयति पुंयोगग्रहणम् अनुवर्तते इत्यर्थः। तत्प्रयोजनमाह आचार्या इति। अत्र पुंयोगाभावं विशदयति स्वयं व्याख्यात्री इति धर्मोपदेष्ट्री इत्यर्थः। यस्मात् धर्मान् आचिनोति सः आचार्यः। यस्य सकाशात् धर्मस्य आचयनं करोति नाम स्वीकरोति यस्मात् सः आचार्यः भवति इति स्मरणादिति भावः इति। एते केचन विशेषाः अत्र वर्तन्ते। अग्रे पुनः वार्तिकमस्ति। वार्तिकञ्च इत्थं वर्तते अर्यक्षत्रियाभ्यां वा स्वार्थे इत्यस्ति। अर्यश्च क्षत्रियश्च अर्यक्षत्रियौ ताभ्याम् अर्यक्षत्रियाभ्यां वा विकल्पेन स्वार्थे स्वस्य अर्थः स्वार्थः इति। कः अर्थः वार्तिकस्य व्याख्याता कथयति इति वार्तिकम् आनुङीषौ इति शेषः स्वार्थे इति व्याख्यानलभ्यं तेन पुंयोगनिरासः। एवं खलु। पुंयोगविषयः नास्ति अत्र। कथयति अतएव भाष्ये अर्याणि अर्या इत्येव उक्तं पुंयोगे एव प्रवृत्तौ तु उपाध्यायी इतिवत् अर्यी इति ङीषमेव उदाहरेत्। अर्यशब्दं व्याचष्टे स्वामिनी वैश्या वा इति। मूले उक्तं खलु स्वामिनी वैश्या वा। अर्याणि अर्या एवं खलु। तर्हि प्रकृते स्वार्थे इत्युक्तं खलु। अतः प्रकृते स्वामिनी अथवा वैश्या नाम वैश्यवर्णविशिष्टा इति भावः। अतः एतद्वार्तिककारणात् प्रकृते आनुम् अपि भवति ङीष् अपि भवति परन्तु स्वार्थे एव भवति। नाम तस्य शब्दस्य स्वकीयः यः अर्थः वर्तते तस्मिन्नेव अर्थे भवति न तु भिन्नार्थे इति भावः। एवं खलु। इति एकमुदाहरणम्। अपरमपि उदाहरणमत्र वर्तते क्षत्रियाणि क्षत्रियाः। व्याख्याता कथयति एवं पूर्वम् उक्तं खलु अर्यशब्दविषये सर्वं समाप्तः खलु विचारः सर्वोऽपि। अर्यशब्दं व्याचष्टे स्वामिनी वैश्या वा इत्यर्थः। अर्यः स्वामिवैश्ययोः इति निपातनादिति भावः। नाम अस्मिन् सूत्रे अर्यशब्दः अनयोः अर्थयोः निपातितः इति। अस्तु क्षत्रियशब्दविषये अग्रिमपाठे अत्र द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे ऊनत्रिंशः पाठः अथवा नवविंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।